बहु दूरादत्र अस्मान् उद्बोधयितुं समागताः सन्ति। आहिताग्नयः वर्तन्ते। आहिताग्निः इत्युक्ते यः आदिनम् अग्निं संरक्ष्य अग्न्यानुष्ठानं सम्पादयति। श्रौताग्निः, स्मार्ताग्निर्न श्रौताग्निः, तस्यैव आहिताग्निशब्देन व्यपदेशः। तादृशाः इमे ज्येष्ठाः आचार्याः सम्प्राप्ताः इति अस्माकं मोदस्य विषयः। अतः अहं संयोजकान् आचार्यान् पाण्डेयवर्यान् सम्प्रार्थये यत् अलङ्करणवस्तुभिः स्वागतं कुर्वन्तु इति। नरेश सिंह महोदयाय आचार्यैः केवलं प्रक्रियाग्रन्थे एव न, आर्थिकग्रन्थेपि बहु श्रमः विहितः अस्ति। वाक्यपदीये एते अत्यन्तं मूर्धन्यः विद्वांसः क्वापि वा व्याख्यानं कर्तुं प्रभवन्ति। तेन सह धात्वाख्यातम् इत्येकः ग्रन्थः, यः भूषणसारस्य अस्माभिः यथा पठनं क्रियते तथा पठनयोग्यः कारिकारूपः ग्रन्थः अपि विलिखितः। महाकाव्यं च एतैः अकारि, अतः तेषां वैदुष्यं महत्। अस्मदनुकूलत्वेन ते इदानीमत्र सम्प्राप्ताः। तेषां तद् वर्गपक्षतः वाचिकं स्वागतं कर्तुमहं समन्वयकान् सम्प्रार्थये। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। परम सम्माननीयाः अस्माकं समेषां ज्येष्ठाः आचार्याः विष्णु नम्बूदरी महोदयाः, अच्च अस्माकं विद्याशाखायाः समेपि प्राध्यापकाः, प्रियांशः छात्राः। यथा मया बारं उच्यते यत् अस्मिन् वर्गे अध्यापयितुं ये आगच्छन्तः सन्ति ते देशस्य मूर्धन्याः विद्वांसः वर्तन्ते। अद्य ये भवतः सर्वान् पाठयितुम् आगताः सन्ति, एतेषां यद्यपि विशिष्टम् उद्बोधनम् आसीत्, विशिष्टं व्याख्यानम् आसीत्, तथापि तदर्थमपि एते स्वीकृतिं दत्तवन्तः यत् अहं विशिष्टं व्याख्यानं करिष्यामि। तथा च मध्ये अस्माभिः एवं दृष्टं यत् पङ्क्तयः तावत् मनोरमायाः याः पङ्क्तयः सन्ति तासां पङ्क्तीनामपि व्याख्यानं सम्पूर्णं व्याख्यानं भवेत्। तर्हि मध्ये अजन्त स्त्रीलिङ्गप्रकरणम्, अजन्त नपुंसकलिङ्गप्रकरणम् अधिकम् इति कृत्वा एते निवेदिताः यत् भवन्तः तावत् पङ्क्तिः आश्रित्य एव तावत् पाठयिष्यन्ति चेत् तर्हि अस्माकं समेषां महान् लाभः। तदर्थमपि एते स्वीकृतिं दत्तवन्तः। तथा च एते यद्यपि राजस्थाने नैके आगन्तुं नेच्छन्ति, ग्रीष्म आतपकाले आगन्तुं नेच्छन्ति, यतोहि महान् आतपः भवति, गर्म बहु भवति। तथापि एते स्वीकृतिं दत्त्वा बहु दूरात् केरल प्रदेशात् एते समागताः सन्ति। एतेषां महत् पाण्डित्यमस्ति। व्याकरणस्य यावन्तः अंशाः सन्ति, व्याकरणस्य त्रयः अंशाः इति भवन्तः जानन्ति एव, प्रक्रियांशः, परिष्कारांशः, दर्शनांशश्च। तत्र एतेषु त्रिष्वपि व्याकरणांशेषु एतेषां महान् अधिकारः विद्यते।
तादृशा एते आचार्याः सन्ति। एतान् प्राप्य वयं धन्यधन्याः। भवतां समेषां महत् सौभाग्यमस्ति यत् एतादृशाः आचार्याः अत्र आगत्य भवतः सर्वान् पाठयितुं तावत् अत्र आगताः सन्ति। एते प्रयागराजे मया श्रुताः सन्ति। एतेषां व्याख्यानम् अतीव सम्यक् भवति। तथा च एते कृतश्रमाः आचार्याः। एतेषां न केवलम् एकस्मिन्नेव शास्त्रे श्रमः विद्यते, अपि तु बहुषु शास्त्रेषु एते कृतश्रमाः आचार्याः सन्ति। तथा च तत्र प्रयागराजे एकः प्रश्नः अपि एभिः कृतः आसीत् मदर्थं। तस्य समाधानम् इदानीं किमस्ति, अहं साक्षात् एव अत्र आगताः इति सन्ति पृच्छामि इति यतोहि चिन्तितः सः प्रश्नः तावत् इदानीमपि अनुत्तरितः एव अस्ति। तदर्थं तावत् पुनः तावत् एभिः सह चर्चा करिष्यामि एव। तादृशाः एते विद्वांसः सन्ति इति तावदेव वक्तुम् इच्छामि। अतः भवतां समेषां महान् लाभः भविष्यति एतेषां व्याख्यानेन। अतः एतेषां महोदयानां परिसरपक्षतः, स्वपक्षतः, अस्माकं कुलपति महोदयानां पक्षतः, अस्माकम् अखिल भारतस्तरे ये संयोजकाः सन्ति, आचार्य कुलदीप शर्माणः तत्पक्षतः, अस्माकम् अत्र समित्यां यावन्तः अधिकारिणः सन्ति तत्पक्षतः एतेषाम् आचार्य विष्णु नम्बूदरी महोदयानां परावरज्ञानां विदितवेदितव्यानाम् एतेषां हार्दं स्वागतम् अभिनन्दनं प्रकल्प्य, तथा इदानीं साक्षात् एव एतेषां पार्श्वे गच्छामि यत् एते भवतः सर्वान् पाठयन्तु। तेन भवतां समेषां नूनमेव लाभः भविष्यति इति मे विश्वासः अस्ति। अतः साक्षात् एव इदानीं प्रणतिपूर्वकं निवेदनमस्ति, इदानीं पाठयन्तु। ध्वनि तावत् रिकार्ड् सम्यक् भविष्यति। रिकार्ड् चलति वा? रिकार्ड् मध्ये ध्वनि सम्यक् आगच्छति। श्रीगुरोश्चरणाम्भोज यस्यां दिशि विराजते तस्यै दिशे नमस्कुर्मः कायेन मनसा विरा। भाष्यकारं वररुचि भाष्यकारं पतञ्जलि पाणिनिं सूत्रकारं च अनुमित्रय। अथ अजन्तस्त्रीलिङ्गप्रकरणम्। रमेति कौमुद्यां रमाशब्दस्य व्युत्पादनं क्रियते सर्वासु विभक्तिषु। तत्र रमा इत्यस्मात् शब्दात् सूर्यसमोच्चष्टाभ्याम् इत्यादि ज्ञाप्रातिपदिकात् इत्यधिकृत्य सूर्यसमोच्चष्टाभ्याम् इति सूत्रेण प्रथमैकवचनविवक्षाय सुप्रत्ययः कर्तव्यः। तथा च रमा सु इति भवति। हल्ङ्याभ्यो दीर्घात् सुतिस्य वर्तकं हलिति सूत्रेण सुलोभे रमा इति रूपं सिद्ध्यति। तत्र पृच्छति रमाशब्दः कथं निष्पद्यते? रमधातोः अच् प्रत्यये रमशब्दो भवति। रमा इति कृदन्तशब्दो भवति। तस्मात् अजाद्यतष्टाप् इति सूत्रेण तापि कृते रमा इति भवति। अयं शब्दः इदानीं तावन्तो भवति, प्रत्ययान्तो भवति। यदि प्रत्ययान्तः तर्हि अर्थवदथादरप्रत्ययः प्रातिपदिकम् इति सूत्रेण खलु प्रातिपदिकसंज्ञा विधीयते। तत्र अप्रत्ययः इति तत्र प्रतिषेधः क्रियते। प्रत्ययान्तानां प्रातिपदिकसंज्ञा नास्ति इत्युच्यते। तर्हि रमाशब्दोऽपि प्रत्ययान्तः, तर्हि कथं प्रातिपदिकसंज्ञा? असत्यां प्रातिपदिकसंज्ञायां प्रातिपदिकादित्यधिकृत्य विहितस्य सुप्रत्ययस्य कथम् उत्पत्तिः? रमा सु इति रमा शब्दात्
सुप्रत्ययः कथं कर्तुं शक्यते प्रातिपदिकात् खलु सुप्रत्ययः कर्तुं शक्यते रमाशब्दः प्रातिपदिकसंज्ञो नास्ति चेत् कथं सुप्रत्ययः इति प्रश्नः जायते तत्र उत्तरमुच्यते मनोरमायां लिङ्गविशिष्टपरिभाषया प्रातिपदिकत्वात् स्वादयः रमा इत्यादिभ्यः स्त्रीप्रत्ययान्तेभ्यः प्रातिपदिकात् यदा स्त्रीप्रत्ययाः उत्पद्यन्ते क्रियन्ते ततः परमपि स्त्रीप्रत्ययान्तत्वे सत्यपि तेषां रमा इत्यादीनां स्त्रीप्रत्ययान्तानां शब्दानां प्रातिपदिकत्वं भवति अप्रत्ययः इति यः प्रतिषेधः स प्रतिषेधः स्त्रीप्रत्ययान्तेषु न व्याप्रियते तथा च रमा इति टाबन्तोऽयं शब्दः प्रातिपदिकसंज्ञकः एव तस्मात् सुप्रत्ययः कर्तुं शक्यते कथं स्त्रीप्रत्ययान्तानां प्रातिपदिकसंज्ञा स्त्रीप्रत्ययान्तानां प्रत्ययान्तत्वे सति अप्रत्यये इति प्रतिषेधे च सति व्याकरूपे कथं तदनादृत्य प्रातिपदिकत्वं भवति इति चेत् तत्र लिङ्गविशिष्टपरिभाषा इति परिभाषा वर्तते लिङ्गविशिष्टपरिभाषा इत्युक्ते प्रातिपदिकग्रहणे लिङ्गविशिष्टताविग्रहणम् इति काचित् परिभाषा विद्यते तया परिभाषया प्रातिपदिकग्रहणे यत्र यत्र प्रातिपदिकं गृह्यते प्रातिपदिकविशेषो वा गृह्यते तत्र सर्वत्र तेषां प्रातिपदिकस्य प्रातिपदिकविशेषस्य वा ग्रहणं भवति किञ्च स्त्रीप्रत्ययान्तानामपि तेषां तत्र ग्रहणं भवत्येव लिङ्गविशिष्टस्यापि ग्रहणं भवति इति परिभाषा वर्तते तथा च तया परिभाषया प्रातिपदिककार्याणि सिद्ध्यन्ति प्रातिपदिकत्वमेव अतिदिश्यते स्त्रीप्रत्ययान्तेषु प्रातिपदिकत्वम् अतिदिश्यते तया परिभाषया तस्मात् लिङ्गविशिष्टपरिभाषया प्रातिपदिकत्वात् स्वादयः एवञ्च रमाशब्दात् सुप्रत्ययः कथमुत्पद्यते इति चेत् लिङ्गविशिष्टपरिभाषया भवति यत्तु एवं सिद्धान्तः प्रौढमनोरमायाम् अयं सिद्धान्तः यत्तु इदानीं पूर्विकैः कैश्चित् अन्यथा तत्र प्रतिपादनं कृतं रमाशब्दात् सुबुत्पत्तिं प्रति तैः अन्यो हेतुरुक्तः किं यत्तु आबन्धत्वादिति आबन्धत्वात् रमाशब्दः आबन्धः खलु स्वादयः सूर्यसमोक्षष्टाभ्याम् इति सूत्रं च कस्मिन् अधिकारे विद्यते न्याप्रातिपदिकादित्यधिकारे विद्यते तत्र न्याप्रातिपदिकादित्यत्र नी आप् प्रातिपदिक इति त्रयाणां ग्रहणमस्ति ण्यन्तात् आबन्धात् प्रातिपदिकाच्च पक्ष्यमाणाः प्रत्ययाः भवन्ति तर्हि आबन्धादित्युक्तं खलु रमाशब्दः आबन्धो भवति तथा च आबन्धत्वात् सुप्रत्ययः कर्तुं शक्यते इति तत्र कौमुद्यां रमाशब्दात् सुप्रत्ययः कथम् उत्पन्नः इति प्रश्नं प्रति आबन्धत्वात् इत्युत्तरं तैरुक्तं तत्तु न इति प्रौढमनोरमाकाराः वदन्ति किञ्च तत्र व्याख्यायां किम् उक्तं यच्च व्याचक्षुः प्रत्ययान्तत्वात् अप्रातिपदिकत्वेपि पृथक् न्यापोर्ग्रहणात् न्याप्रातिपदिकादित्यत्र प्रातिपदिकात् पृथक् न्यापोर्ग्रहणात् तत्र रमाशब्दस्यापि आबन्धत्वात् सुप्रत्ययः सुलभः इति व्याख्यानमपि कृतं तदुभयं न इति कथयति कुतः न्याग्रहणस्य अन्यार्थतायाः प्रागेव उक्तत्वात्
तत्र ज्ञाग्रहणादिति सूत्रव्याख्यावसरे एव एतदुक्तं कौमुद्यां किं लिङ्गविशिष्टपरिभाषयैव सिद्धे ज्ञाग्रहणं ज्ञाबन्धात् अध्ययोत्पत्तिः यथा स्यात् एवञ्च ज्ञापोर्ग्रहणं प्रति तत्र फलमन्यदस्ति तत्र अन्यार्थत्वं वर्तते इति कृत्वा ज्ञाग्रहणेन अत्र सुप्रत्ययोत्पत्तिः न सम्पादनीया किन्तु लिङ्गविशिष्टपरिभाषया एव तत्र वक्तव्या इति स्थितिः। अयम् अंशः इदानीं मनोरमायां वर्तते। तत्र शब्दरत्ने तस्य शब्दरत्नमपि दृष्ट्वा अग्रे गच्छामः। लिङ्गविशिष्टेति तया परिभाषया प्रातिपदिकत्व तद्व्याप्य धर्माणां विशिष्टे बोधनेन तया प्रातिपदिकत्वादित्यर्थः। तया परिभाषया लिङ्गविशिष्टपरिभाषया प्रातिपदिकत्व तद्व्याप्य धर्माणां विशिष्टे बोधनेन प्रातिपदिकत्वं तत्र बोध्यते प्रातिपदिकत्वव्याप्य धर्माश्च बोध्यन्ते। कुत्र लिङ्गविशिष्टे स्त्रीप्रत्ययान्ते इत्यर्थः। स्त्रीप्रत्ययान्तस्य प्रातिपदिकत्वमपि बोध्यते प्रातिपदिकत्वव्याप्य धर्मवत्वमपि बोध्यते। तथा च लिङ्गविशिष्टपरिभाषया प्रातिपदिकत्वं सिद्धं इत्यर्थः। तत्र प्रातिपदिकत्वव्याप्य धर्मः न केवलं प्रातिपदिकसंज्ञाप्रयुक्तकार्याणि बोध्यन्ते किन्तु प्रातिपदिकत्वमेव तत्र अतिदिश्यते प्रातिपदिकत्वव्याप्य धर्मवत्वमपि तत्र अतिदिश्यते। ध्वनितं चेदं बहुव्रीहेरൂധसः इत्यत्र भाष्ये बहुव्रीहेरൂधसो ङीष् इति सूत्रमिति तत्र ऊधोन्दात् बहुव्रीहेः स्त्रियां ङीष् विधीयते। कुण्डोध्नी इत्युदाहरणम्। तत्र कुण्डमिव ऊधः यस्याः सा इति विग्रहे कुण्डसु ऊधस् सु इति स्थिते अनेकभिन्नपदार्थ इति बहुव्रीहौ सुबोधादिप्रातिपदिकयोरिति सुब्लुकि कुण्ड ऊधस् कुण्डोधस् इति वर्तते। इदानीं यस्याः सा इति स्त्रीत्वविवक्षा वर्तते। तथा च बहुव्रीहेरൂधसो ङीष् तत्र यदा ङीष् भवति तदानीं समासान्तः प्रत्ययोऽपि कर्तव्यः। ऊधसोनङ् इति वर्तते। तत्र समासान्तप्रकरणे ऊधसोनङ् ऊधोन्दस्य बहुव्रीहेः अनङ्गादेशोऽपि विधीयते। तथा च कुण्डोधस् इत्यत्र तत्र अनङ् एवञ्च सकारस्य अनङ् कुण्डोधन् कुण्डोधन्। इदानीं बहुव्रीहेरൂधसो ङीष् इति ङीष् अपि भवति कुण्डोधन् ई इति भवति अल्लोपोनः इति तत्र अल्लोपे कुण्डोध्वनी इति भवति। अत्र किं ध्वनितं चेदम् अत्र भाष्ये किं ध्वनितमिति प्रातिपदिकत्वं तद्व्याप्य धर्माश्च अतिदिश्यन्ते अनया लिङ्गविशिष्टपरिभाषया स्त्रीप्रत्ययान्तेषु प्रातिपदिकत्वम् एवं तद्व्याप्य धर्माश्च अतिदिश्यन्ते इति यदुक्तं तत् कथं लब्धं प्रातिपदिकग्रहणे लिङ्गविशिष्टस्य ग्रहणं केवलम् अनया परिभाषया एतत् सर्वं तत्र साध्यते इति कथं लभ्यते इति चेत् एतत् कथं ध्वनितं तत्र कुण्डोध्वनी इत्यत्र नद्यर्तश्च इति सूत्रेण कप् प्रत्ययः आशङ्कितः भाष्ये। नद्यन्तात् बहुव्रीहेः तत्र कप् प्रत्ययः आशङ्कितः।
नद्यन्तात् बहुव्रीहेः इति कथं? यतः कुण्डम् इव ऊधः यस्याः सा इति कुण्डोधस् तावदेव तत्र बहुव्रीहित्वमस्ति। तत्र नीषीकृते तद्विशिष्टस्य बहुव्रीहित्वमस्ति इति अस्मादेव तत्र भाष्यात् अनुमीयते। तथा च प्रातिपदिकसंज्ञैव स्त्रीप्रत्ययान्तेषु न केवलं प्रातिपदिककार्यार्हता किन्तु प्रातिपदिकसंज्ञैव अतिदिश्यते। अप्रत्यय इति प्रतिषेधं धिक्कृत्य प्रातिपदिकसंज्ञैव प्रत्ययान्तत्वे इति तत्र अनया परिभाषया बोध्यते इत्यादि। इदानीं मूले किमस्ति? मूले नाम कौमुद्यां रमा इति तत्र वर्तते। कः विषयः? वदामि। कुण्डोध्नी इति वर्तते खलु। कुण्डोध्नी इत्यत्र कथं प्रक्रिया? कुण्डशब्दस्य ऊधशब्दस्य च सकारान्तस्य च बहुव्रीहौ खलु। तत्र बहुव्रीहौ किं सिद्ध्यति? कुण्डोधस् इति सकारान्तं प्रातिपदिकं लभ्यते। तस्मात् यदा बहुव्रीहेरूधसो ङीष् इति ङीष् प्रत्ययः कर्तव्यः, तस्मिन् कर्तव्ये ऊधसोऽनङ् इति सूत्रेण अनङ्गादेशः समासान्तो विधीयते। इदानीं कुण्डोधन् इति जातं, सकारस्य अनङ्गादेशः कुण्डोधन्। कुण्डोधन् ङीष् इत्यस्ति। इदानीं ङीषन्तस्य प्रातिपदिकत्वं नास्ति खलु। ङीषन्तस्य प्रातिपदिकत्वं नास्ति। कुण्डोधन् इति तावतः एव खलु प्रातिपदिकत्वं, तावदेव खलु बहुव्रीहित्वं च। कप्पु प्रत्ययः कस्मात् विधीयते? नद्यन्ताद् ऋदन्तात् बहुव्रीहेः कप्पु विधीयते। एवञ्च नद्यन्तात् बहुव्रीहेः इति तत्र नद्यन्तस्य नाम ङीषन्तस्य तावतः बहुव्रीहित्वं तत्र उच्यते खलु। तेन किं ज्ञायते? बहुव्रीहित्वं कुत्र अस्ति? समासे समासत्वं कुत्र अस्ति? प्रातिपदिके वर्तते। बहुव्रीहित्वमपि तत्रैव वर्तते। एवञ्च सकारान्तस्य प्रातिपदिकत्वं समासत्वं बहुव्रीहित्वम् इति वर्तते। एवञ्च प्रातिपदिकत्वव्याप्यधर्माः समासः समासत्वं बहुव्रीहित्वम्। एतत् सर्वम् इदानीं ङीषिकृते तद्विशिष्टे समुदाये तत्र अतिदिश्यते अनया परिभाषया इति अस्माद् तत्र आधारात् भाष्यव्यवहारात् अस्माभिः अनुमीयते इति। न तु साक्षात् तदुक्तं, किन्तु एतादृशविचारात् विचार अवसरे एवं व्यवहारः कृतः इति ततः अस्माभिः अनुमीयते। इदानीं कौमुद्यां रमाशब्दः निष्पादितः। अनन्तरं वर्तते औङ आपः। आबन्धादङ्गात् परस्य औङश्ची स्यात्। औङ इत्यौकारविभक्तेः संज्ञा। रमे रमाः सम्बुद्धौ च। रमा रमे रमाः इति प्रक्रियां कृत्वा हे रमे हे रमा हे रमे हे रमाः इति इदानीं सम्बोधनप्रथमैकवचनं तत्र प्रक्रिया प्रदर्शनीया। रमा सु इत्यस्ति, तत्र सम्बुद्धिः वर्तते। रमा सु। इदानीं सम्बुद्धौ च इति सूत्रेण आवः एकारस्यात् सम्बुद्धौ। रमा इति आकारस्य आबन्धस्य आकारस्य एकारः रमे सु इत्यस्ति। येन ह्रस्वात् सम्बुद्धेः इति सूत्रेण येनन्तत्वात् सम्बुद्धेः हलः लोभः हे रमे इति सिद्ध्यते। तत्र प्रौढगुणर्मकारः किं वदति? येन ह्रस्वादिति
परत्वात् प्रतिपदोक्तत्वाच्च सम्बुद्धौ च इत्येत्वे कृते हल्ङ्यादिलोपो न प्राप्नोति। परत्वात् प्रतिपदोक्तत्वाच्च सम्बुद्धौ च इत्येत्वे कृते हल्ङ्यादिलोपः न प्राप्नोति। इदानीं रमा सु इत्यवस्थायां तदानीमेव हल्ङ्याभ्यो दीर्घात् सुतिस्य वृत्तं हल् इति क्रियते। रमासु इत्यवस्थायां प्रथमं हल्ङ्यादिलोपः क्रियते, ततः परं प्रत्ययलक्षणेन तत्र सम्बुद्धिपरगत्वम् आश्रित्य सम्बुद्धौ च इति एत्वे कृते रमे हे रमे इति सिद्ध्यति खलु। तत्र उच्यते परत्वात् प्रतिपदोक्तत्वाच्च सम्बुद्धौ च इति एत्वं क्रियते। रमासु इत्यवस्थायां हल्ङ्याभ्यो दीर्घादिति सूत्रेण सुलोभः कर्तव्यो वा प्राप्नोति, किञ्च सम्बुद्धिपरगत्वात् सम्बुद्धौ च इति सूत्रेण आबन्धस्य एत्वमपि प्राप्नोति। इदानीं आबन्धात् परस्य सम्बुद्धेर्लोपो वा सम्बुद्धौ परतः आबन्धस्य एत्वं वा युगपदुभयोः प्रवृत्तौ परत्वात् तत्र एत्वं कर्तव्यम् इत्युच्यते। तदेव परत्वात् सम्बुद्धौ च इत्येत्वे कृते। तत्र परत्वात् तत् पश्चात् शब्दरत्ने वक्ष्यते। परत्वात् इत्यत्र विशेषं वक्ष्यते। प्रतिपदोक्तत्वाच्च इदानीं परत्वादेव यदि हेयत्वं सिद्ध्यति तर्हि किमर्थं प्रतिपदोक्तत्वाच्च इत्युच्यते? प्रतिपदोक्तत्वात् सम्बुद्धौ च इत्येत्वे कृते हल्ङ्यादिलोपो न प्राप्नोति इति वक्तव्यं। परन्तु किमुक्तं परत्वात् प्रतिपदोक्तत्वाच्च इति। तत्र परत्वात् इति कथमुच्यते? परत्वात् कथं व्यवस्था भवति? यत्र विप्रतिषेधो भवति पूर्वपरयोः यदा विप्रतिषेधो भवति तदा खलु विप्रतिषेधे परङ्गार्यम् इति प्रवर्तते। तर्हि रमासु इत्यवस्थायां हल्ङ्यादिलोपः हल्ङ्यादिसूत्रं सम्बुद्धौ च इति सूत्रम् अनयोर्द्वयोः सूत्रयोः युगपत्प्राप्तिः। युगपत्प्राप्तिमात्रेण तत्र परत्वं न भवति। विप्रतिषेधो नाम न केवलं तत्र युगपत् प्राप्तिः। युगपत्प्राप्तौ कयोः युगपत्प्राप्तौ? अन्यत्र चरितार्थयोः द्वयोः एवम् अन्यत्र चारितार्थं प्रदर्शनीयम्। ययोः द्वयोः शास्त्रयोः अन्यत्र परस्पर अबाधितस्थले तत्र चारितार्थ्यं यदा भवति तदानीमेव तयोः तुल्यबलत्वं भवति। तुल्यबलयोः तयोः यदा युगपदेकत्र प्रसङ्गः तदानीं तुल्यबलविरोधो भवति। तुल्यबलविरोधो हि विप्रतिषेधः। अत्र इदानीं तुल्यबलत्वं प्रदर्शनीयम्। तुल्यबलत्वं कथं प्रदर्श्यते? अन्यत्र चारितार्थ्यं प्रदर्श्य तुल्यबलत्वम् उपपादनीयम्। सम्बुद्धौ च इति सूत्रेण विधीयमानमेत्वं सम्बुद्धावेव भवति। हल्ङ्याभ्यो दीर्घादिति सूत्रं तु सम्बुद्धौ तदितरसौ च नाम प्रथमैकवचने यदा सम्बोधनविवक्षा नास्ति प्रथमैकवचने तत्रापि हल्ङ्यादिलोपः प्रवर्तते। तत्र सम्बुद्धौ च इति सूत्रस्य प्राप्तिर्नास्ति। एवञ्च सम्बुद्धौ च इति एतस्य यत्र प्राप्तिर्नास्ति प्रथमैकवचने सम्बोधनेतरस्थले तत्र हल्ङ्यादिलोपः चरितार्थः। हल्ङ्यादिलोपस्य यत्र प्राप्तिर्न भवति
तादृशे स्थाने सम्बुद्धौ च इत्यस्यापि प्राप्तिर् इत्यस्य चारितार्थ्यं वक्तव्यम्। तद् वक्तुं न शक्यते खलु। यथा सम्बुद्धः एव सम्बुद्धौ च इति सूत्रं प्रवर्तते, सम्बुद्धौ अन्यादिलोपोऽपि प्रवर्तते। एवञ्च परत्वादिति न युक्तम् इति कृत्वा प्रतिपदोक्तत्वादिति हेत्वन्तरम् उक्तम्। तत्र विशेषोऽपि अस्ति। तत्र शब्दरत्ने वर्तते परत्वादिति इति प्रतीकमुपादाय शब्दरत्नकारो वदति असम्बुद्धौ हल्यादिलोपश्चरितार्थः तदुक्तम्। कृते लोपे ये त्वं सावकाशम् इति अभिमानः। नाम सम्बुद्धौ च इत्यस्य हल्यादिलोप अप्रवृत्तिस्थले चारितार्थ्यं वक्तव्यम्। तदानीमेव तयोः तुल्यबलत्वं भवति। तदिदानीम् एवं मन्यते, अभिमन्यते। एवं परत्वादिति हेतुं यो वक्ति स एवं मन्यते किं कृते लोपे येत्वं चरितार्थम्। कृते लोपे नाम हल्यादिलोपः क्रियतां प्रथमम्। हल्यादिलोपे कृते येत्वं चरितार्थं खलु। इदानीं तत्र हल्यादिलोपः लोपो भवति, न तु लुमान् न। तस्मात् कृते लोपे हल्यादिलोपे कृते प्रत्ययलक्षणेन येत्वं तत्र इत्युक्ते येत्वं सावकाशं तदानीमपि येत्वस्य प्रवृत्तिरस्ति। पुनः तत्र हल्यादिलोपः तदानीं तत्र बाधो नास्ति खलु। प्रथममेव तत्र हल्यादिलोपः कृतः। इदानीं तत्र हल्यादिलोपस्य बाधं विना पश्चात् युगपत् यदा प्राप्तिर्भवति तर्हि तदानीं तत्र लोपः प्रवर्तते, बाधित्वा प्रवर्तते इति स्वीक्रियते। लोपे कृते पश्चात् तु इदानीं युगपत् इति नास्ति। सम्बुद्धौ च इति सूत्रं प्रत्ययलक्षणेन प्रवृत्तिमर्हति। तादृशं चारितार्थ्यम् आदाय उभयोश्चरितार्थयोः कथञ्चित् तत्र उपपाद्यते, तुल्यबलत्वं कथञ्चित् उपपाद्यते। तदेतत् युक्तं नास्ति इति कृत्वैव एवम् अभिमानः इत्युक्ते। तत्र परत्वादिति हेतुं वदतः अयम् अभिमानः यत् लोपे हल्यादिलोपे कृते पश्चात् अवसरो वर्तते खलु, तावता तदपि प्रबलम् इदमपि प्रबलम् इति उभयोः तुल्यबलत्वमस्तु। तथा च तुल्यबलविरोधोऽप्यस्ति इति तत्र विप्रतिषेधः कथञ्चित् उपपादयितुं शक्यते। विप्रतिषेधे परं कार्यम् इति परत्वादेव व्यवस्था सिद्ध्यति इति अभिमानः। परन्तु तत्र किञ्चित् तत्र अस्वारस्यं वा अयुक्तिर्वा वर्तते एव। अतः उच्यते अनयोः बलं तुल्यं नास्ति। कुतः? प्रतिपदोक्तत्वात्। प्रतिपदोक्तत्वं नाम अपवादत्वं। तत्र अपवादत्वात् सम्बुद्धौ च इति येत्वमेव प्रबलम्। तत्र अपवाद तदितरयोः बलं तुल्यं नास्ति। तस्मात् परत्वे विप्रतिषेधो नास्ति इति प्रतिपदोक्तत्वात् प्रतिपदोक्तत्वादेव अत्र व्यवस्था वक्तव्या। तत्र विशेषः उच्यते। प्रतिपदोक्तत्वात् सम्बुद्धौ च इत्येत्वे कृते प्रथमं किं कृतं? रमासु तत्र सम्बुद्ध प्रतिपदोक्तत्वात् सम्बुद्धौ च इति एत्वं कृतं रमेषु इत्यस्ति। इदानीम् आबन्धत्वं नास्ति, हल्याभ्यो दीर्घादिति सूत्रस्य प्रवृत्तिर् नास्ति। अतः हल्यादिलोपो न प्राप्नोति। तर्हि एङ्घः सम्बुद्धेर् इति सूत्रेण एव अत्र लोपो वक्तव्यः इति। एत्वे कृते हल्यादिलोपो न प्राप्नोति। तत्र अस्ति
शब्दरत्नं प्रथमं पश्यामि। ननु प्रतिपदोक्तत्वाच्च इति हेतुः किमर्थमुच्यते? ननु सत्यभिसम्भवे बाधनम् इति न्यायविरोधः। अत आह प्रतिपदोक्तत्वाच्च इति। सत्यभिसम्भवे बाधनम् इति न्यायविरोधः कुत्र? परत्वाद् यदा व्यवस्था उच्यते तदा सत्यभिसम्भवे बाधनम् इति न्यायस्य विरोधः। सत्यभिसम्भवे बाधनम् इत्युक्ते इति न्यायः कः इति चेत् तत्र असति सम्भवे बाधनं सत्यभिसम्भवे बाधनम् इत्यस्ति। तत्र दृष्टान्तद्वयमस्ति, अस्माभिः तत्र श्रुतं स्यात्। ब्राह्मणेभ्यो दधि दीयताम्, तक्रकौण्डिन्यन्याय। ब्राह्मणेभ्यो दधि दीयतां तक्रं कौण्डिन्याय। कौण्डिन्योऽपि ब्राह्मणेषु अन्यतमः। ब्राह्मणेभ्यो यदा दधि दीयते तदा कौण्डिन्यायापि दीयते, दातुं शक्यते। तक्रं कौण्डिन्याय इति द्वितीयेन वाक्येन कौण्डिन्याय तक्रमपि दीयते। एवञ्च कौण्डिन्यः दध्यपि प्राप्स्यति, तक्रमपि प्राप्स्यति। सम्भवः सः दध्ना तत्र अन्नं मिश्रीकृत्य भोक्ष्यते, तक्रञ्च पिबेत्, एवं सम्भवति। सत्यपि सम्भवे बाधनं भवति, असति सम्भवे एव बाधनम् इति अन्योन्यायः। तत्र को दृष्टान्तः? तत्र ब्राह्मणाः भोज्यन्ताम्, ब्राह्मणाः भोज्यन्ताम् इति प्रथमं गुरुणा उच्यते। माढरकौण्डिन्यौ परिवेविषाताम्, माढरकौण्डिन्यामपि ब्राह्मणेषु अन्यतमौ। तर्हि ब्राह्मणा भोज्यन्ताम् इति वचनम् अवलम्ब्य आश्रित्य माढरकौण्डिन्यावपि तत्र भोजनार्थं ब्राह्मणेषु उपविशत्सु इमावपि उपविशतु वा, माढरकौण्डिन्यौ परिवेविष्टाम् इति वचनम् आधृत्य एतौ तत्र पङ्क्तौ नोपविशतः किन्तु परिवेषणं कुरुतः इत्येवं वा? एतदुभयं युगपत् न सम्भवति, असति सम्भवे बाधनं भवति। तस्मात् तत्र ब्राह्मणा भोज्यन्ताम् इति उत्सर्गः। माढरकौण्डिन्यौ परिवेविष्टाम् इदं वाक्यं तत्र अपवादः। द्वयोर्वचनयोः परिपालनम् असम्भवमिति कृत्वा तत्र द्वितीयं वाक्यम् अनुसृत्य परिवेषणमेव तत्र भोजनं बाध्यते परिवेषणेन। भोजनवाक्यं परिवेषणवाक्येन बाध्यते असति सम्भवे। सति सम्भवे तु किमर्थं बाधनं भवति? द्वयोरपि वाक्ययोः परिपालनं भवतु। ब्राह्मणेभ्यो दधि दीयताम् इति वाक्यमपि मया अनुस्रियते, कौण्डिन्याय तक्रं दीयताम् इति वाक्यमपि मया अनुस्रियते। तर्हि उभयोर्वाक्ययोः पालनं मया क्रियते, एवं भवति खलु। तस्मात् सत्यपि सम्भवे बाधनम् इति न्यायविरोधः। सत्यपि सम्भवे बाधनम् इत्येव दृश्यते लोके। यद्यपि सम्भवः तथापि कौण्डिन्यायाः तक्रमेव दीयते, न तु प्रेक्षापूर्वकारी कश्चित् ब्राह्मणेभ्यो दधि दीयतां तक्रं कौण्डिन्याय इति वचनद्वयं श्रुत्वा द्वितीयं वचनमेव पालयति, एवं खलु। यद्यपि उभयोः वाक्ययोः पालनं तत्र सम्भवति, तथापि द्वितीयवाक्यमेव तत्र पाल्यते। इदं शास्त्रेपि अङ्गीक्रियते, सत्यपि सम्भवे बाधनं भवति। तथा च यद्यपि पश्चात् एत्वं कर्तुं शक्यते, प्रथमं हल्यादिलोपं कृत्वा पश्चादेत्वं कर्तुं यद्यपि शक्यते, सम्भवति, तथापि तत्र हल्यादिलोपः
ये त्वं बाधते इत्येव युक्तं सत्यपि सम्भवे बाधनं भवति इति न्यायः यदि अस्माभिः शास्त्रे आश्रीयते तर्हि परत्वादित्येष इति यत् प्रदर्शितं तदा अयुक्तं सत्यं खलु अतः एव द्वितीयं तत्र कारणमुक्तं प्रतिपदोक्तत्वाच्च इति भवतु वा विरोधोऽतः प्रतिपदोक्तत्वाच्च इति प्रतिपदोक्तत्वाच्च इत्यस्य अर्थः अपवादत्वाच्च इत्येव अर्थः तत्र अपवादत्वं नाम तदप्राप्तियोग्ये अचारितात् तदप्राप्तियोग्ये अचारितात् तदेव तत्र प्रतिपदोक्तत्वं प्रत्यपि तत्र बीजम् अनवकाशत्वमेव तदप्राप्तियोग्ये नाम हल्यादिलोप अप्राप्तिस्थले सम्बुद्धौजा इत्यस्यापि प्राप्तिर्वक्तुं न शक्यते हल्यादिलोपः उभयत्र सौ सावेव सम्बुद्धौजा इति तस्मात् अपवादत्वमेव तत्र फलति उत्सर्गापवादयोश्च किं तुल्यबलत्वाभावात् परत्वादिति निधनम् अयुक्तम् इति तत्र प्रतिपदोक्तत्वरूपं तत्र हेतुम् आश्रित्य सम्बुद्धौजा इति हेत्वमेव प्रथमं कर्तव्यम् हेत्वे च कृते हे रमे सु इत्यवस्थायां हन्याभ्यो दीर्घादिति सूत्रं न प्रवर्तिष्यते कुतः दीर्घौ आप नास्ति अस्ति खलु ए इति दीर्घौ यौ ज्ञापौ तदन्ताच्च इति किल इति खलु सूत्रार्थः ए इति दीर्घत्वमस्ति योऽयम् एकारः सः आपस्थाने कृत इति स्थानोद्भावेन अयम् आबेव तथा च दीर्घः आवस्ति एव तस्मात् इदानीमपि एत्वे कृतेपि संज्ञादिसूत्रेणैव लोपः क्रियताम् तदेव तत्र उच्यते स्थानयोद्भावाद् आप्तुेपि स्थानयोद्भावाद् आप्तुेपि आगाररूपत्वाभावात् आवि प्रश्नेषकृतः आगाररूपः यः आपु इति यतः क्रियते अतः दीर्घग्रहणमपि प्रत्याख्यातं तस्मात् आगाररूप अभावात् तेन सूत्रेण कर्तुं न शक्यते इति कस्मिन् पक्षे आगारं प्रश्लिष्य दीर्घप्रत्याख्यानं यदि अङ्गीक्रियते तस्मिन् पक्षे खलु किं स्थानोद्भावेन कर्तुं न शक्यते इत्युच्यते परन्तु यथाश्रुतेपि येङ्गहस्वादिति इदानीम् आगारप्रश्नेषु मा भूत् दीर्घग्रहणं च अस्ति तदा सम्भवतां दोषाणां तु परिहारान्तरं भवतु अन्यत्र विस्तारः इदानीं दीर्घौ यौ ज्ञापौ इत्येव सूत्रार्थः इति स्वीक्रियते यथाश्रुतसूत्रमेव अङ्गीक्रियते चेदपि हन्यादिलोपः कर्तुं न शक्यते कुतः यथाश्रुतेपि हन्याभ्यो दीर्घात् सुखस्य वृत्तं सूत्रेण लोपो विधीयते येन ह्रस्वात् सम्बुद्धेः इति सूत्रेणापि इदानीं रमेषु इत्यवस्थायां येङन्तत्वमस्ति सम्बुद्धिः हलपि अस्ति तथा च येङ् इति सूत्रस्य प्रवृत्तिं प्रति निमित्तं वर्तते हन्यादिसूत्रमपि तत्र स्थानोद्भावमाश्रित्य प्रवर्तयितुं शक्यते तर्हि तत्र केन सूत्रेण अत्र प्रक्रिया कर्तव्या इति चेत् प्रक्रिया का युक्ता तत्र येङ् हल्याभ्यो दीर्घादिति सूत्रं पूर्वं येन ह्रस्वात् सम्बुद्धेरिति परं सूत्रं तत्र पूर्वपरयोः सूत्रयोः युगपत् प्रसङ्गे परं भवतु
तदेव किल युक्तवान् तथा यथा श्रुतेऽपि येन ह्रस्वादित्येव इति लोभस्यैव परत्वेन न्याय्यत्वात् इत्युक्ते इति भावः इति वदतः को अभिप्रायः हल्यादिसूत्रेणापि वा लोभः कर्तुं शक्यते परन्तु तत्र शब्दरत्नकारः कथयति युगपत्प्रसङ्गमात्रेण तत्र परत्वेन व्यवस्था वक्तुं न शक्यते हल्याभ्यो दीर्घादिसूत्रेण लोभः प्राप्नोति येन ह्रस्वादिसूत्रेणापि लोभः प्राप्नोति उभयोरपि प्रवृत्तिं प्रति तत्र निमित्तसमवधानमस्ति तर्हि तत्र परं भवतु इति चेत् युगपत्प्रसङ्गः एव तत्र प्रदर्शितः अन्यत्र चारितार्थ्यं ययोः द्वयोः एकत्र च युगपत्प्रसङ्गः तत्र विप्रतिषेधः उपन्यस्यते इति स्थितिः तदत्र नास्ति वक्तुं शक्यते इति कृत्वा योगपद्यसम्भवेपि विप्रतिषेधः इत्यभिमानेन इदं युगपत्प्रसङ्गमात्रेण विप्रतिषेधः इति अभिमानेन इदम् उक्तं वस्तुतः यद् पूर्वमुक्तं तत्र किं पूर्वमुक्तं परत्वात् प्रातिपदिकमुक्तत्वात् च इत्यत्र यदुक्तं तत्सर्वम् अत्रापि वक्तुं शक्यते परत्वादिति उपन्यासस्य या युक्तिः सा युक्तिः अत्रापि वर्तते खलु तस्मात् येनह्रस्वात् सम्बुद्धेरिति कौमुद्या येनह्रस्वात् सम्बुद्धेरिति सूत्रेण लोभः उक्तः स एव युक्तः कुतः परत्वान्न किन्तु तत्र आप् इति सिद्धान्तः आकारप्रश्लेषः वर्तते अस्मिन् पक्षे येनह्रस्वादित्येव वक्तुं शक्यते शक्यते हे हरे इत्यत्र येन ह्रस्वात् सम्बुद्धे इत्यस्य कोऽर्थः येनन्तात् ह्रस्वान्तात् परस्य इति विहितस्य विहितस्य सम्बुद्धेव एव हरो लोपः इति तदिदानीं हे हरे इत्यत्र शक्यते हरिसु ह्रस्वस्य गुणः इति गुणे कृते हरे इत्यत्र भवति तत्र तु हल्म्यादिसूत्रं न प्रवर्तते अनन्तरं तर्हि हरिसु इत्यवस्थायामेव तर्हि एङन्तस्य किम् उदाहरणम् एवमेवं भवतु अत्रापि विहितविशेषणं चेत् अत्रापि प्रसरति खलु अत्रापि रमा इत्यस्मात् खलु विधीयते इदानीम् एङ् इति प्रत्याहारः किमर्थः इति प्रश्नः परविशेषणं चेत् एङन्तात् परः यः सम्बुद्धवयो हरे हरे इत्यत्र एङ्ह्रस्वात् सम्बुद्धे इति लोकस्य तत्र जायदार्थ्यं वक्तुं शक्यते यत्र हल्ङ्यादिलोपो नास्ति हल्ङ्यादिलोपस्य च असम्बुद्धो जायदार्थ्यमस्ति उभयोः युगपत्प्रसङ्गे परत्वात् हेङ्ह्रस्वादिति वक्तुं शक्यते तर्हि परत्वेन यदि योगपद्यसम्भवेपि विप्रतिषेधः इत्यभिमानेन इदम् इति अभिमानेन इत्यस्य वर्तते पूर्वोक्तार्थस्मारिकः इत्यस्ति
अभिमानः इत्युक्ते एवं मन्यते इत्यर्थः वस्तुतः तथा न इति अभिमानेन पूर्वोक्तार्थः स्मारितः इत्येव अस्ति शब्दरत्ने इतोपि विचारः कर्तव्यः इत्यभिमानेन इति वर्तते अहं मन्ये पूर्वोक्तार्थे एव स्मारितः इत्यस्ति तत्र भैरव्यं पूर्वोक्तार्थः कः अपवादत्वात् इत्येव तदनीमेव अनेन तत्र उभयोः चारितार्थं दर्शितं हरे इत्यादौ चारितार्थमस्ति चिन्तयन्तु भवन्तोपि चिन्तयन्तु अहमपि चिन्तयामि इदानीं समयः तत्रैव इति आलोचनायां पङ्क्तिः अग्रे न गच्छति विचारणीयोऽयम् अंशः अनन्तरं याडावः इति कौमुद्यां याडावः इति रमायै इत्यत्र रमायै इति प्रक्रियायां रमाङे इत्यवस्थायां याडावः आपःपरस्य ङिद्वचनस्य याडागमः स्यात् वृद्धिरेति रमायै इत्यस्ति तत्र यद्यपि यडित्येव उचितं न च अतो गुणे इति परिरूपावत्तिः अकारोच्चारणसामर्थ्येनैव तद्बाधात् तथापि उच्चारणार्थोकार इति सम्भाव्येत तत्र रमा ङे इत्यवस्थायां याडावः इति सूत्रेण याडागमो विधीयते ङे प्रत्ययस्य रमा इति आकारो वर्तते यड् इति क्रियते चेत् यडागमो वा भवतु याडागमो वा भवतु य ए इत्यवस्थायां वृद्धिरेजि इति सूत्रेणैव वृद्धिः कर्तव्या तथा च आकारो वा भवतु अकारो वा भवतु एकारे परे पूर्वपरयोर्वृद्धिश्चेत् रमायै इति तु इष्टं सिद्ध्यति किमर्थं याड् इति दीर्घकृतः इति प्रश्नः यद्यपि यडित्येव उचितं तदानीं यदि यडित्ये क्रियेत कश्चित् दोषः स्यात् अतो गुणे इति पररूपावत्तिः य ए इति अवस्थायाम् अतो गुणे इति पररूपे सति ये इत्येव भवति न तु यै इति वृद्धिर्न सिद्ध्यति तथा आशङ्कितुं न शक्यते किन्तु कुतः अकारोच्चारणसामर्थ्येनैव तद्बाधा
यदि अधोगुणे इति पररूपम् इष्टं तर्हि ये इति किल रूपं रमा ये इति रूपं भवति। यदि रमा ये इति रूपम् इष्टं तर्हि यड् इत्यपि नोच्येत, युडागमः उच्येत। अन्यत्रापि युडागमः कृतः, ङे प्रत्ययस्य युडागमः। तथा च ये इति सिद्ध्यति। अकारम् उच्चार्य अतो गुणेन पररूपं सम्पाद्य ये इति रूपसम्पादन अपेक्षया युडागमं विधाय केवलं यकारः युज्यते, प्रक्रियालाघवमस्ति। तथा कर्तुं शक्ये। तथा अकृत्वा अकारमेव यदाचार्यः उच्चारितवान् तत् सामर्थ्येनैव तत्र पररूपबाधः इति। तस्मात् यडित्येव उचितम् इति स्थितम्। तथापि तर्हि किमर्थम् आचार्यः या इति आकारं कृतवान् इति चेत् एवं वक्तुं शक्यते, उच्चारणार्थः अकारः इति सम्भाव्येत। यडापः इत्युच्यमाने कदाचित् केवलयकारः उच्चारयितुं न शक्यते, कश्चिदच्च तत्र अवश्यम् उच्चारणीयः। सः उकारो वा भवतु, इकारो वा भवतु, अकारो वा, सर्वोपि उच्चारणार्थत्वं तु अकारस्यापि भवितुमर्हति खलु। तथा च यडिति यडापः इति चेत् सूत्रं, तर्हि अयम् अकारः उच्चारणार्थः इति सम्भाव्येत। तस्मात् आकारे एव कृतः इति। तत्र शब्दरत्नकारः कथयति, न इदमपि उक्त्वा कथयामि। किं कथयति? तत्र शब्दरत्ने किमस्ति वा? वृद्धिरेचि यत्तु तथा च रमा याट् ए इत्यस्ति। या इत्याकारस्य ए इति एकारेण सह एकादेशे वृद्धिरेचि सूत्रेण वृद्धौ एकादेशे रमायै इति भवति। तत्र यत्तु प्राचा आडश्चा इत्युदाहृतम्। तत्र याट् ङे इत्यवस्थायां याट् इत्यत्र आट् वर्तते खलु, तम् आडं स्वीकृत्य आडश्चा इति वृद्धिः तत्र प्राचा तथा प्रक्रिया कृता। तन्न याट् स्याडोः टकारस्य समुदायानुबन्धत्वेन आडः अभावात्। याट् इत्यत्र यः आट् इति अंशः एवं स्याट् सर्वनाम्न स्याट् ह्रस्वश्च इत्यत्रापि स्याट् इत्यत्रापि आट् वर्तते। अत्र यथा आडश्चेति वृद्धिः सर्वस्य इत्यत्रापि आडश्चेति तैः प्रदर्शितम्। उभयत्रापि टकारस्य समुदाय अनुबन्धत्वेन याट् स्याट् इत्यत्र अनुबन्धः टकारः समुदायं प्रति अनुबन्धः, न तु अवयवं प्रति। समुदाय अनुबन्धत्वेन तथा च आट् इति नास्ति। अयं टकारः या इति समुदायं प्रति भवति, न तु आकारं प्रति। तस्मात् अवयवं प्रति यदि टकारः अनुबन्धो न तर्हि आट् इत्यपि नास्ति। तत्र शब्दरत्नकारः कथयति आडश्चेत् उदाहृतमिति। समुदाय अवयवयोः सन्निधाने अनुबन्धः उभयोपकारकः। आडश्चेत् उदाहर्तुरयमाशयः। याट् ङे इत्यवस्थायां वृद्धिरेचीति मास्तु आडश्चेति सूत्रेण वृद्धिरस्तु इति वदतः कोऽभिप्रायः? समुदाय अवयवयोः सन्निधाने या इति समुदायोऽपि वर्तते, आ इति तदवयवोऽपि वर्तते। उभयोः सन्निहितः अयं टकारः अनुबन्धः उभयोपकारकः। समुदायं प्रति अनुबन्धः अयं भवन्
अवयवं प्रत्यपि तत्र अनुबन्धत्वेन उपकारको भवतु तत्र क्लेशो नास्ति इति आडश्च इति सूत्रेण वृत्तिं कुर्वताम् अभिप्रायः। न च अयम् अनर्थकः तत्र कश्चित् वदेत् किं याट् इत्यत्र यः आट् सः अनर्थकः यथा प्रौढवान् इत्यत्र ऊढवान् इत्यत्र कृतप्रत्ययोऽपि वर्तते कृतवदप्रत्ययोऽपि कृतो ऊढवान् इत्यत्र अथवा गतवान् इत्यत्र तशब्दो वर्तते तवान् इत्यपि वर्तते तत्र अर्थवग्रहणेन अनर्थकस्य इति वर्तते तद् तेन तया परिभाषया अत्रापि याट् इति वर्तते आडश्च इति सूत्रे यः आट् सः अन्यः याट् मध्ये अवयवभूतः यः आट् सः अनर्थकः अर्थवग्रहणेन अनर्थकस्य इति परिभाषया अत्र समाधानं वक्तुं शक्यते खलु इति चेत् कुत्रापि आट् सार्थको नास्ति सर्वत्र आट् अनर्थक एव यत्र अनर्थकः अर्थवांश्च तत्र अर्थवतो ग्रहणं भवति प्रकृते तु याडित्यत्र अवयवोऽपि आट् अनर्थकः आडश्च इति यत्र आडजादीनाम् इति यः आट् सोऽपि अनर्थक एव तस्मात् न चायम् अनर्थकः अनर्थकत्वम् आदाय अर्थवद्ग्रहणपरिभाषा अत्र व्यापारयितुं न शक्यते कुतः आटः अर्थवतः क्वाप्यभावात् इति तदाशयः किमाशयः आडश्चेत् उदाहर्तुराशयः यः आडोभावादिति मूले याट् स्याडोः टकारस्य समुदायानुबन्धत्वेन इह आडोभावादिति मूले वर्तते तत्र शब्दर्थकारः अयं भावः सानुबन्धकनिर्देशेषु प्रायोगिकरूप असम्भवात् औपदेशिकरूपग्रहणमिति घसंज्ञासूत्रे भाष्ये स्पष्टम् सानुबन्धकनिर्देशेषु यत्र यत्र सानुबन्धकः निर्दिश्यते तत्र सर्वत्रापि सः निर्दिश्यमानः शब्दः प्रायोगिको न प्रयोगे न दृष्टः प्रायोगिकरूप असम्भवात् औपदेशिकरूपग्रहणम् तस्मात् सानुबन्धको यो निर्देशः सानुबन्धकस्य तस्य रूपस्य कुत्र स्थितिः इति चेत् उपदेशे एव औपदेशिकमेव तद्रूपं सानुबन्धकं रूपम् औपदेशिकमेव सर्वत्र प्रायोगिकं नास्ति न तस्मात् औपदेशिकप्रायोगिकयोः औपदेशिकस्यैव इति वर्तते प्रायोगिकरूप असम्भवात् औपदेशिकरूपग्रहणम् इति घसंज्ञासूत्रे भाष्ये उपदेशे च तेषाम् इत्संज्ञकत्वात् उपस्थिततद्गुणवतामेव प्रदेशेषु भानमिति उपदेशे च इदानीम् आडश्च इत्यादिस्थले आडजादीनाम् इत्यादिस्थले आट् तत्रैव टकारस्य इत्संज्ञकम् एवं याडावः इत्यत्र याट् तत्रैव टकारस्य इत्संज्ञकम् उपदेशे च तेषाम् इत्संज्ञकत्वात् उपस्थिततद्गुणवतामेव प्रदेशेषु भानम् प्रदेशेषु अपि कथम् इति चेत् टकारेत्संज्ञकाकारस्य इदानीं रमायै इत्यत्र यः या शब्दः श्रूयते सः टकारेत्संज्ञकः या शब्दः इत्येवं तत्र
प्रदेशेषु भानम् इति प्रदेशेषु आडश्च इत्यादि वृद्धिप्रदेशेषु तकारेत्संज्ञकः यः आकारः ततः अचिपरे वृद्धिः इत्येव तत्र वाक्यार्थः। तकारेत्संज्ञकः यः आकारः इति च वाक्यार्थे स्वीक्रियमाणे याट् इत्यत्र यः आकारः सः टकारेत्संज्ञकः न। रमा या ए इति अवस्थायाम् अत्र यकारोत्तरवर्ती यः आकारः सः टकारेत्संज्ञकः न। यस्तु आडजादीनामिति आट् एवम् आट् नद्याः इत्यादि स्थले स तु टकारेत्संज्ञकः आकारः इति वक्तुं शक्यते। कुतः इति चेत् उपदेशेन तेषाम् इत्संज्ञकत्वात् उपस्थिततद्गुणवदामेव प्रदेशेषु भानमिति टकारेत्संज्ञकाकारस्य इत्यादि क्रमेण अर्थः आडश्च इत्यत्र प्रकृतौ तु निष्ठा इति सूत्रे भाष्ये स्फुटमेतत् पाणिनेश्च तत्र तत्र विशिष्टोपदेशे तात्पर्येण याट् इत्यत्र यकार आकार विशिष्टः यः समुदायः तत्रैव तात्पर्यं न तु आकारमात्रे तात्पर्यं तत्र तत्र विशिष्टोपदेशे एव तात्पर्येण तत्प्रयुक्त इत्संज्ञकेन विशिष्टोपदेशं प्रत्येव तत्र टकारस्य इत्संज्ञा अपि भवति। तत्प्रयुक्त उपदेशप्रयुक्त इत्संज्ञकेन तस्यैव टित्वादिव्यवहारः उपदेशस्यैव उपदेशे अन्त्यस्यैव इत्संज्ञा या इति समुदाय एव तत्र समुदायं प्रत्येव उपदेशतात्पर्यं समुदायोपदेशे तात्पर्यमस्ति। अतः समुदाय एव तत्र उपदिश्यमानः तस्यैव तत्र अन्त्यस्य हरः इत्संज्ञापि भवति इति तदवयवम् आकारं प्रति टकारस्य इत्संज्ञा न भवति इति तस्यैव टित्वादिव्यवहारः न अवयवस्य अवयवस्य टित्वम् इति अवयवः टित्व इति व्यवहारः न युक्तः। तदुपदेशे तात्पर्याभावात् अवयवोपदेशे तात्पर्याभावात् अवयवस्यापि तत्र टित्वादिव्यवहारो न युज्यते इत्ययं भावः तस्य तत्र मूलस्य भावः। याट् स्याटोः तकारस्य समुदाय अनुबन्धत्वं समुदायं प्रत्येव टकारस्य अनुबन्धत्वम् आकारं प्रति अनुबन्धत्वं नास्ति इति कृत्वा प्रकृते याट् इत्यत्र आट् इति नास्ति अतः आडश्च इति सूत्रं प्रवर्तते सूत्रेण वृद्धिर्वक्तुं न शक्यते। एतेन औपदेशिकस्य अचिपरत्व अभावेन न वृद्धिप्राप्तिः नेष्यते च तत्र वृद्धिः प्रयोगे तु न आट् इति आडश्च इत्यसङ्गतम् इत्यभासते। अस्मिंश्चित् तत्र प्रसङ्गे एवं किञ्चिदस्ति क्वचित् ग्रन्थे किम् औपदेशिकस्य अचिपरत्व अभावेन आडश्च इति सूत्रम् आटः अचिपरे वृद्धिरेकादेशः इति किल वक्तव्यं तत्र आडः अचिपरे औपदेशिकस्य अचिपरत्व अभावेन यः आट् भवति तत्र आकारस्य अचिपरकत्वं नास्ति मध्ये टकारेण व्यवधानात्
औपदेशिकस्य आकारस्य अच्युपरत्व अभावेन न वृद्धिप्राप्तिः नेष्यते च तत्र वृद्धिः प्रयोगे तु आडश्चायति सूत्रस्य ऐधता इत्यादि स्थले यत्र वृद्धिः प्रदर्शनीया तत्र आ एधते इति एधता इति किल वर्तते तत्र तु आट् नास्ति इति कृत्वा एवञ्च टकारविशिष्टः आकारः टकारसहितः आकारः प्रयोगे नोपलभ्यते उपदेशे उपलभ्यते तत्र टकारेण व्यवधानात् अच्युपरत्वं नास्ति तथा च आडश्च इति वृद्धिविधानमेव असङ्गतम् इति कश्चित् आक्षेपः क्वचित् कृतः तदपि अयं भावः इति विवरणेन तत्र समाप्यते कुतः आडश्च इति वाक्यस्य कोऽर्थः टकारेत्संज्ञकाद् आकारात् अचिपरे इति कथनेन तत्र अचिपरत्वं लब्धम् खलु आडश्च इति टकारेत्संज्ञकाद् आकारात् अचिपरे इदानीं तत्र आडश्च इति वाक्यं वृद्धिविधायकं वाक्यं तु सङ्गतमेव प्रयोगे वा उपदेशावस्थायां वा इति विचारो नास्ति वाक्यस्य लक्ष्यं तु सङ्गतम् आक्षेप्तुः को अभिप्रायः आट् इति समुदायः उपदेशे एव वर्तते औपदेशिकस्य तस्य आकारस्य अच्युपरत्वं न सम्भवति तर्हि प्रयोगे वर्तते वा इति अन्वेषणीयं प्रयोगे टकारो नास्ति तस्मात् आडः इति तत्र वृद्धिविधानस्यैव असाङ्गत्यम् इत्याक्षेपः समाधानं तु टकारेत्संज्ञक आडश्च इति वाक्यस्य टकारेत्संज्ञक आकारात् अचिपरे इत्येव तदानीम् अच्युपरत्वं तु लभ्यते याडावः इति अभूत् इदानीं सर्वनाम्नः स्यात् ह्रस्वश्च सर्वनाम्नः स्यात् ह्रस्वश्च सर्वस्यै इत्यत्र सर्वशब्दात् आदि सर्वा इत्यस्ति ङे प्रत्ययः सर्वा ङे इत्यत्र आबन्धात् सर्वनाम्नः परस्य ङितः स्याडागमस्य एवञ्च सर्वा स्या ए तत्रापि वृद्धिरेचि इति वृद्धौ सर्वनाम्नः स्यात् ह्रस्वश्च सर्वा इति आपः ह्रस्वोऽपि स च सर्वस्यै इति भवति दीर्घोच्चारणं प्राग्वत् तत्रापि एवमेव यडावः इतिवत् स्यडा स्यट् ह्रस्वश्च इति कर्तुं शक्यते यद् उक्तं तत्सर्वम् अत्रापि योजनीयं स्या ए इत्यवस्थायामपि वृद्धिरेचि इति वृद्धिः सिद्ध्यति उच्चारणसामर्थ्यात् अतो गुणो बाध्यते फलरूपं बाध्यते उच्चारणार्थत्वं तु न इति व्याख्यानात् गम्यते अत्र वदन्ति सर्वनाम्नः असुं च इत्येव सूत्रेणां सर्वनाम्नः स्यात् ह्रस्वश्च इति मास्तु मा भूत् सर्वनाम्नो असुं च इति भवति एवञ्च याडिपरे ङित्वाद् अन्त्यादेशे असुमि सर्वस्यै इत्यादि सिद्धम् स्यात्करणे ह्रस्वविधाने च प्रयोजनं चिन्त्यम् स्यात्करणं किमर्थं ह्रस्वविधानं च किमर्थं स्यात् ह्रस्वश्च इति व्यर्थं किन्तु सर्वनाम्नः असुं च अलम् एवं सूत्रे सति कथं प्रक्रिया सर्वा
ङे इत्यस्ति। याडावः इति सूत्रेण याट् क्रियते। सर्वा यै इत्यस्ति। सर्वा इति आकारस्य असुङ् असुङ् इति ङित् भवति इति कृत्वा ङिच्च इति अन्त्यादेशो भवति। आकारस्य स्थाने असुङ् सर्वस्तु इति जातम्। इदानीं ह्रस्वमपि न विधेयो सर्वस्तु इति जातं यै इति सर्वस्यै इति इष्टं सिद्ध्यति। तथा च स्याट्करणं ह्रस्वविधानं च व्यर्थं तत्र गौरवमस्ति इति आगतम्। अत्र इयं चिन्ता। ततः पूर्वं याडि परे इति इत्यस्ति शब्दरत्ने। याडि परे इति अन्तरङ्गत्वात् पूर्वं याड् इति भावः। सर्वनाम्नः असुं च इति सूत्रस्य अर्थः सर्वा ङे इत्यवस्थायां याडावः इति सूत्रेण ङेरि याड आगमः कर्तव्यो वा सर्वनाम्नः असुम् इति सूत्रेण आकारस्य सर्वा इत्याकारस्य असुनादेशः कर्तव्यो वा परस्य याडागमः पूर्वस्य असुनादेशः तयोः युगवत्प्राप्तयोः प्रथमं किं कर्तव्यम् इति चेत् अन्तरङ्गत्वात् पूर्वं याट् याडावः इति सूत्रेण याट् विधीयते। सर्वनाम्नः असुम् इति सूत्रेण असुम् विधीयते। तत्र अन्तरङ्गत्वात् याट् प्रथमं प्रवर्तते। कथं याडः अन्तरङ्गत्वम् इति चेत् आवन्तादङ्गात् परस्य ङेः याडागमो विधीयते। सर्वनाम्नः आवन्तस्य सर्वनाम्नः असुनादेशो विधीयते। तत्र सर्वनामसंज्ञापि अपेक्षिता। पूर्वस्य सर्वनामसंज्ञापि आवश्यकी। याडावः इति याडागमं प्रति तत्र सर्वनामसंज्ञा न अपेक्षिता इति तत्र संज्ञा निमित्तत्वेन आश्रीयते इति संज्ञाकृतबहिरङ्गत्वम् असुनादेशस्य। अतः याड आगमः अन्तरङ्गत्वात् प्रथमं याडि कृते आकारस्य असुनादेशे सर्वस्य इति इष्टं सिद्ध्यति। अपवादः वक्तुं शक्यते। तदेव अग्रे उच्यते। तदा असुङ् याड् अपवादः याडः अपवादः असुङ् इति अग्रे वक्ष्यते। याड अपवादः इति भवता उच्यते वा? तदग्रे उच्यते। इदानीं याडि परे इति मूलं वर्तते खलु। मनोरमायां याडि परे इत्यस्ति खलु। प्रथमं याट् क्रियते चेत् खलु प्रथमं याट् क्रियते। इदानीं याडि परे असुनादेशः। सर्वा ङे इत्यवस्थायां ङे प्रत्यये परे असुङ् प्रथमं न। मूले किमस्ति याडि परे आकारस्य असुङि इति किल। तत् प्रथमं याट् कर्तव्यः खलु। प्रथमं याट् कर्तव्यश्चेत् कथं असुं याडोः युगवत्प्राप्तयोः याट् प्रथमं कस्मात् क्रियते इति चेत् अन्तरङ्गत्वात् इत्युच्यते। अन्तरङ्गत्वं कथम् इति विचारे सति तत्र सर्वनामसंज्ञा असुङं प्रति निमित्तम् अपेक्षितम्। याडागमं प्रति अल्पमेव निमित्तम् अपेक्षितम् इति अन्तरङ्गत्वं वक्तुं शक्यते खलु। आवः आकारस्य असुनादेशः प्रत्ययस्य याडागमः।
एवञ्च विषयभेदात् तत्र अपवादत्वं किमर्थम् उच्यते? अन्तरङ्गबहिरङ्गविचारः क्रियते। कुतः? बाध्यबाधक अतएव याटिपरे इत्यस्य उपवादनं कथञ्चित् कर्तव्यमिति कृत्वा शब्दरत्नकृता अन्तरङ्गत्वात् याट् इति भावः। याटिपरे इति वदतः दीक्षितस्य भावः कः? अन्तरङ्गत्वात् याट् प्रथमं क्रियते। याटिपरे आकारस्य असुमादेशे सर्वस्य इति इष्टं सिद्ध्यति। तत्र दीक्षितस्य इति न, अत्र वदन्ति ये वदन्ति याटिपरे आकारस्य असुमि सर्वस्य इत्यादि सिद्ध्यति, तथा च स्यात्करणं ह्रस्वविधानं च गुरुभूतम् इति ये वदन्ति, तैः कथं तत्र याट् परः प्रथमं क्रियते, याट् परगत्वम् असुनः कथं भवति इति चेत् अन्तरङ्गत्वात् इति वक्तव्यम्। अन्तरङ्गत्वं कथं वक्तव्यम् इति चेत् तत्र संज्ञाकृतबहिरङ्गत्वं तैः आश्रयणीयं, पश्चात् तत्सर्वं निरसनीयमस्ति। अत्र इयं चिन्ता मूले मनोरमायामस्ति। अत्र इयं चिन्ता असुञ्चा इत्युक्ते सर्वनाम्नोऽसुञ्जा इति न्यासे अमुष्यै इत्यादि न सिद्ध्येत्। कथं न सिद्ध्यति? अदस् शब्दात् ङे प्रत्ययः, स्त्रीत्व त्यदादीनामः इति सूत्रेण दकारस्य अकारः, सकारस्य अकारः, अतो गुणे इति पररूपे अदा ङे इत्यवस्थायां तत्र टाप् अदा ङे इत्यस्ति। इदानीं सर्वनाम्नोऽसुम् इति तत्र याडावः इति सूत्रेण याट् क्रियते। सर्वनाम्नोऽसुम् इति असुङ् अपि क्रियते। इदानीं किम् अभूत्? अदस् इत्यस्ति, अदस् ये यै इत्यस्ति, अदस्यै इत्यस्ति, अदस् यै इत्यस्ति खलु। अदस् इत्यत्र इदानीम् अदसोसेर् धातुदोमः इति सूत्रेण दकारस्य मकारः तत्र ततः परस्य उकारो वा कर्तव्यः, तत् कर्तुं शक्यते वा इति प्रश्नः। अदसः असेः इत्यस्ति, सकारान्तस्य न भवति, सकारान्तत्वे सति मुत्वं न भवति। इदानीम् असुनादेशे प्रथमं क्रियमाणे सकारान्तम् इति कृत्वा मुक्तं न भवति। तथा च अदस्यै इत्येव रूपम्, अमुष्यै इति न सिद्ध्यति। यदि पूर्वम् उक्तं क्रियते तर्हि अदा यै इत्यवस्थायाम् अमूयै इति भवति। तदानीं ततः परं मुक्त्वे कृते असुङ् कर्तव्यम्। तदानीम् ऊकारस्य असुङ्, तदानीम् अवस्यै इति भवति, अमुष्यै इति तु न सिद्ध्यति। इत्यादि। तर्हि अमुष्यै इति सिद्ध्यति खलु? न, अमुष्यै इति सिद्ध्यति वा न वा? प्रथमम् अदस्यै इति वा अमस्यै इति वा भवति, परन्तु शब्दरत्ने एवमस्ति, इत्याद्येव न सिद्ध्यति, इत्यादि न सिद्ध्येत् इत्यस्ति। इत्यादि अदा यै इत्यवस्थायाम् आकारस्य असुमादेशः क्रियताम्, आकारस्य असुमादेशः अदस् इत्यस्ति।
इदानीं अधसोऽसेर्धातुदोमः इत्यत्र तत्र अन्यापि व्याख्या वर्तते तदेव उच्यते पूर्वमसुनि असान्तत्वाभावेन मुत्वा अनापत्तिः पूर्वं मुत्वे तु असिद्धिः स्पष्टैव एवञ्च तर्हि अमुष्ये इत्यादि न सिद्ध्येत् सत्यम् इत्याद्येव न सिद्ध्येत् अमुष्ये इति एकमेव रूपं यथा स्यात् तथा अस्माभिः प्रक्रिया कर्तव्या इदानीं तु सर्वनाम्नोऽसुं च इति पक्षे अदस्ति अमुष्ये इति रूपद्वयं प्राप्नोति इति वदति अमुष्ये इति कथञ्चित् सम्पादयितुं शक्यते इति अभिप्रायः अमुष्ये इति रूपं सम्पादयितुं शक्यते कथम् इति चेत् अमुमुयङ् इत्यादिवत् व्याख्याभेदेन रूपद्वयम् इह अपि स्यात् तत्र अधसोद्रेः पृथङ् मुक्तम् अधसोद्रेः पृथङ् मुक्तम् केचिदिच्छन्ति लत्ववत् केचिदन्त्यसदेशस्य नेत्येके असेर्हि दृश्यते इत्यस्ति तत्र असेर्हि तत्र तर्हि अमुम् अञ्जति इत्यर्थे अधस् शब्दे उपपदे अञ्चु धातोः क्विपि अदद्र्यङ् अमुमुयङ् अदमुयङ् इति रूपत्रयं भवति तत्र किं सा कारिका मुत्तुम् अधसोऽसे अधसः अद्रेः पृथङ् मुक्तम् अधस तत्र विश्वग्देवयोश्च टेरद्रि विश्वग्देवयोश्च विश्वक्शब्दस्य देवशब्दस्य सर्वनाम्नश्च तेः अद्रि इत्यादेशो विधीयते तर्हि अधस् इत्यत्र अस् इति टेः अद्रि आदेशः क्रियते अदद्रि इति भवति अदद्रि अञ्ज् इत्यस्ति इदानीं अदद्रि इत्यत्र दकारद्वयमस्ति अधसोऽसेर्धातुदोमः इत्यत्र असेः इत्युक्ते असकारान्तस्य इति एकोऽर्थः यदादीनामः इति सूत्रेण यस्य सकारस्य अकारो विधीयते तत्र इति अन्योर्थः असकारान्तस्य इति यदा अर्थः तदानीमपि अदद्रि इत्यत्र द्वयोर्दकारयोः वा अन्त्यसदेशस्य दकारस्य एकस्यैव वा इति तत्र व्याख्याभेदो वर्तते अन्त्यसदेशस्य इति ये वदन्ति तेषाम् अदमुयङ् इति रूपम् अविशेषात् दादु तद् प्रथमो वा भवतु अन्त्यो वा भवतु दादु दोमः इति चेत् उभयोरपि दकारयोः मकारः उभयत्र उकारोपि भवति इति अमुमुयङ् इति भवति सकार तदादीनामः इति सकारस्य स्थाने यत्र अकारो भवति तत्रैव इति पक्षे अदद्र्यङ् इत्यपि भवति तथा च सा रीतिः यदि अत्र अवलम्ब्यते तर्हि अधसोऽसेर्धातुदोमः इत्यत्र असेः इत्यत्र तदादीनामत्वं यत्र क्रियते तत्रैव इति स्वीकार्यते तदादीनामः इति यत्र तत्रैव तथा च अदा टाप् इत्यत्र तदात्तित्वं कृतं खलु एवम् अमुमुयम् इत्यादिवत् व्याख्याभेदेन रूपद्वयम्
इह अपि स्यात् मुत्वपक्षे आप्तस्थानिकत्वेन असुमः प्रत्ययतया इदानीम् अदा यै इत्यस्ति अदा यै इत्यस्ति इदानीम् असकारान्तत्वमस्ति सकारान्तत्व अभावः वर्तते अस्ति खलु यथा अमुमुयङ् अदमुयङ् इति रूपद्वयं भवति तद्वत् अत्रापि सकारान्तत्वं नास्ति अदा इत्यस्ति एवञ्च सकारान्तत्व अभावात् मुत्वं क्रियते तथा च अदा इत्यत्र दकारस्य मकारः आकारस्य उकारः आकारस्य प्रथमम् आकारस्य असुङ् आदेशः अदस् प्रक्रिया क्लेशो वर्तते तत्र अदा अदा यै इत्यस्ति इदानीम् आपः स्थाने असुङ् क्रियते अदुस् इत्यस्ति अदस् इत्यस्ति अदस् इत्यस्ति इदानीम् असुङ्गः अदस् इत्यासीत् अकारः कृतः ततः परं तावपि कृतं पूर्वसवर्णदीर्घश्च जातः अदा ए इति वर्तते व्याडागमेन अदा यै इति जातम् इदानीम् असुमादेशः भवति आकारस्य स्थाने ङित्वा दन्तादेशः तर्हि अदास् यै इति जातम् इदानीं मुत्वं कर्तव्यम् अदस् यै इति जातं मुत्वे कर्तव्ये असान्तस्य अदसः इति प्रतिषेधात् प्रकृते सान्तत्वमस्ति अदस् शब्दस्य अतः मुत्वं न भवितुमर्हति अदस्यै इत्येव रूपं स्यात् अमुष्यै इत्यपेक्षितम् तत्र रूपद्वयं कथं सम्पाद्यते यथा अदद्र्यङ् अमुमुयङ् अदमुयङ् इति रूपत्रयं विश्वदेवयोश्चेरद्र्यञ्जता प्रत्यये तत्र सम्पाद्यते एवम् अत्रापि सम्पादयितुं शक्यते व्याख्याभेदेन कथम् इति वदामि त्रयम् अत्र परिशोधयतु अमुमुयङ् इति कथं लभ्यते अत्र तु एवञ्च अमुमुयङ् इत्यादिवत् व्याख्याभेदेन रूपद्वयम् इहापि स्यात् नाम अमुमुयङ् इति कथं भवति असान्तत्वात् अदद्रि अदस् इत्यत्र अस् इत्यस्य तदस्तु अदमुयङ् वा अमुमुयङ् वा उभयत्रापि असान्तत्वमस्ति आकारस्य असुङ् भवति इति कृत्वा तावयम् असुङ् अदशब्दस्य अदस्यै इति तु सम्पादितं खलु तद् भवतु नाम इदानीम् अमुष्या इति इष्टं रूपमपि सिद्ध्यति असुङ् पक्षे कथम् इति प्रदर्शनीयम् इत्यत्रैव इदानीं प्रयासः तत्र यथा अमुमुयङ् अदमुयङ् अदद्र्यङ् इत्यत्र रूपत्रयं व्याख्याभेदेन नाम अदसः असेः इति पदमस्ति खलु तत्र असेः इत्यस्य सकारान्तभिन्नस्य इति एकः अर्थः सकारान्तभिन्नस्य इति एकः अर्थः अन्यो अर्थः त्यदादीनाम् अत्वं यत्र क्रियते सकारस्य स्थाने त्यदाद्यत्वसत्त्वे किं भवति मुक्तं भवति तर्हि अदा इत्यत्र त्यदाद्यत्वमस्ति खलु तदा च मुक्तं भवति
इदानीं सत्यम् इदानीम् इदानीम् अहं वदामि अदा यै इत्यस्ति असुङ् क्रियताम् अदस् यै इत्यस्ति यद्यपि इदं सान्तं परन्तु असान्तस्य इत्यत्र सकारान्तत्वम् इति अर्थः त्यज्यते अन्या व्याख्या स्वीक्रियते यदाद्यत्वस्थले इत्यर्थः स्वीक्रियते सस्य यदा अह भवति तदा तत्र यत्र त्यदाद्यत्वं क्रियते तत्र इत्यर्थः स्वीक्रियते अदा इत्यत्र त्यदाद्यत्वं कृतं तस्मात् मुक्तं भवति खलु तथा च अमुष् अमुस् इत्यस्ति अयम् असुन् आपस्थाने कृतः इति कृत्वा प्रत्ययावयवः तथा च आदेशप्रत्ययो इति षत्वमपि भवति आगतं खलु सत्यम् आदेशावयवत्वेनापि भवितुमर्हति परन्तु तत्र तु सत्यम् आदेशप्रत्ययोः इत्यत्र एकत्र अवयवषष्ठी एकत्र सामानाधिकरणेन इति तत्र उच्यते तदनुरोधेन इदमुक्तम् आदेशस्य प्रत्ययावयवस्य तस्य इति तत्र कथम् एकत्र एतद् एकत्र स्थानषष्ठी एकत्र अवयवषष्ठी इति इत्यपि तत्र विचारो वर्तते कथञ्चित् सौत्रत्वाद् वा समासः सम्पादितः यदा तु आदेश उभयत्रापि अवयवषष्ठी उभयत्रापि अवयवषष्ठी आदेशावयवस्य आदेश प्रत्यय अवयवयो आदेश कुत्र इत्यत्र दोषो तस्मात् आदेश अवयवस्य इत्यर्थो नोच्यते आदेशस्य इत्यमुच्यते तस्मात् अत्र तु असुन् आदेशश्चेदपि सकारः आदेश अवयवश्चेदपि आदेश अवयवस्य इत्यर्थस्तु त्यक्तः परन्तु आप्स्थानिकत्वात् प्रत्ययत्वात् प्रत्ययावयवत्वमाश्रित्य षत्वं तिसृजंसु तत्र प्रत्ययावयवत्वं नास्ति आदेशावयवत्वम् इति तु नाङ्गीयते तथा च मूले किमुक्तम् अत्र इयं चिन्ता असुञ्च इत्युक्ते अमुष्यै इत्यादि न सिद्ध्येत् इत्यस्ति तत्र शब्दरत्नकारः कथयति इत्यादि न सिद्ध्येत् इत्युक्ते इत्याद्येव न सिद्ध्येत् नाम एकमेव रूपं साधनीयं परन्तु रूपद्वयं प्राप्नोति अदस्यै इत्यपि असुं पक्षे अमुष्यै इति इष्टं यद्यपि सिद्ध्यति तथापि तदेकमेव यथा सिद्ध्येते तथा तु इदं सूत्रं नास्ति किन्तु अनिष्टरूपमपि प्राप्नोति इति तत्र दोषः इत्यादि न सिद्ध्येति इत्याद्येव न सिद्ध्यति इति शब्दरत्ने परिष्कारः उक्तः वस्तुतस्तु तदपि उक्त्वा तां खण्डिकां पूरयित्वा समापयामि वस्तुतस्तु मूले वस्तुतस्तु आमि सर्वनाम्नस्तुट् किम् एवञ्च तत्र असान्तस्य इत्यर्थः इत्यत्र स्याग्रहणमपि ज्ञापकमिति भावः तद्भवति इदानीं प्रौढवर्माकारः कथयति सर्वनाम्नस्याट् ह्रस्वश्च इति सूत्रं गुरुभूतं तस्मात् सर्वनाम्नः असुञ्च इत्यस्तु इति केचित् वदन्ति यद्यपि तत्र अमुष्यै इति इष्टं सिद्ध्येत् तथापि अदस्य इत्यनिष्टमपि कदाचित् प्राप्नुयात् अतः यदि सूत्र विपर्य न्यासान्तरं कर्तव्यं तर्हि सर्वनाम्नस्तुट् याडो ह्रस्वश्च इति सूत्रयितुं युक्तम् सर्वनाम्नस्तुट् याडो ह्रस्वश्च सर्वनाम्नस्तुट् याडः आवश्च ह्रस्वः इत्येवं न चैवं याड एव ह्रस्वापत्तिः सर्वनाम्नस्तुट् याडो ह्रस्वश्च इत्यत्र याड एव ह्रस्वः प्राप्नोति तत्र उच्यते दीर्घोच्चारणसामर्थ्यात्
याट् इति दीर्घोच्चारणसामर्थ्यात् ह्रस्वश्च इति ह्रस्वविधानं याडं प्रति चेत् इयट् इत्येव उच्येत तस्मात् दीर्घोच्चारणसामर्थ्यात् ह्रस्वो न भवति ह्रस्वोच्चारणेऽपि अकारसामर्थ्यादेव अतो गुणस्य वारयितुं शक्यत्वं तु तत्र यड् विषयेऽपि तुल्यं याडावः इति प्रयुक्तं तदेव इत्यवधेयम् तत्र मध्ये एको विषयः आगतः तत्र